श्रीहनुमदष्टोत्तरशतनामस्तोत्रम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवीमुद्रप्रदायकः। अशोकवनिकाच्छेत्ता सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षोविध्वंसकारकः। परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदनः। सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वमन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः। काराग्रहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसुतः सीताशोकनिवारणः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः। लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो भीमः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजो रामचूडामणिप्रदः। कामरूपी पिङ्गळाक्षो वार्धिमैनाकपूजितः कबळीकृतमार्ताण्डमण्डलो विजितेन्द्रियः। रामसुग्रीवसन्धाता महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः। कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः प्रसन्नात्मा दशकण्ठमदापहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यः समुद्भवः। इन्द्रजित्प्रहितामोघब्रह्मास्त्रविनिवारकः। पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः। दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः। सीतासमेत श्रीराम पादसेवा धुरन्धरः। इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतम्। यः पठेत् शृणुयान्नित्यं सर्वान् कामानवाप्नुयात्।